ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमप्यागतो रणम् उपगम्य ब्रवीद् रामाम् अगस्त्यो भगवान् ऋषिः राम रामं महाबाहो शृणु गुह्यं सनातनम् येन सर्वा नरीन् वत्सा समरे विजयिष्यसि आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपे नित्यम् अक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतम् पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको एषा तेजस्वी रश्मिभावनः एषा देवसुरगणान् लोकान् पाति गभस्तिभिः एषा ब्रह्मा च विष्णुश्च शिवस्कन्द प्रजापतिः महेन्द्रो धनदकालो यमः सोमो एपां पतिः पितरौ वदवस्साद्या हैस्विनौ मरुतो मनुः वायुर्वाह्नि प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्य खगः पूषा गभस्तिमान् सुवर्णो शम्भुभा